Keep your spine straight. Close your eyes. Relax all your facial muscles. Bear a gentle smile on your face. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. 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 ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Gita practice session. So today's agenda is we are going to grill 1 to 5 verses. Has everybody memorized 1 to 5? Anybody who has not memorized 1 to 5? All have memorized. Oh. So Dhanya will say the first verse. Aradhya will say the second verse. Adya will say the third verse. Fourth verse Padmini ji will say. And again Dhanya will say the fifth verse. This is our first round. Okay, start. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः। Excellent. ॐ श्री भगवानवाच कुतस्त्वकर्ममिदं विषमे समुपस्थितम् अनायादृष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। Very good. क्लैब्यं नास्मगमः पार्थ नैतद्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं यत्रोत्तिष्ठ परन्तप। Excellent. अर्जुन उवाच कथं भीष्मः For you, the fifth one. Padmini ji has to say the fourth one. अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि। Give a power to Shreyo's Shrey. No, instead of saying Shreyo, give a fourth. Shreyo. श्रेयो भोक्तुं भैक्ष्यमपि लोके हत्वार्थकामांस्तु गुरोनिहैव भुञ्जीय भोगान् रुधिर Bhogan, not Bhogan. भोगान् Bhunjiya Bhogan.
भुञ्जीय भोगान् रुधिरप्रदिग्धान्. Correct. Now, Adya will say verse 1, Dhanya will say verse 2, Aradhya will say verse 3, verse 4 again Adya will say, and verse 5 Padmini ji will say. ॐ श्री परमात्मने नमः। तद्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदन. Madhusudanaha, Visarga is there for the first one. मधुसूदनः. Correct. श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. Correct. Very good. क्लैव्यमस्मगमः पाप्ता अशो नैतत्त्वयुपपद्यते. शूद्रं हृदय दौर्बल्यम् त्यक्तोत्तिष्ठ परन्तप. Excellent. Adya. अर्जुन उवाच कथं भीष्ममहं Not Katham, Katham. कथं भीष्ममहं Bhishma. भीष्ममहं संख्ये Sankhye. Not Sankhye. Sankhye. द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वैसूदन. Good. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थ कामांस्तु गुरूणिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. Good. So second round is over. Now for third round, we will have Arjun and Ramya ji also. Hari Om, both of you. Okay. So now what happens? Arjun will say the first verse. Ramya ji will say second verse. Third verse, Dhanya will say. Fourth verse, Adya will say. Fifth verse, Aradhya will say. And Padmini ji will say again the first verse. So we'll begin the round like that. Okay, so let us start the third round now. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः महाप्राण अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदन. मधुसूदनः विसर्ग उवाच मधुसूदनः. उवाच मधुसूदनः. करेक्ट. श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् आर्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. वेरी गुड. क्लैब्यमास्मगमः पार्थ नैतत्त्वयुपपद्यते. शूद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप. Excellent.
अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वैसूदन Not Sudhana, Sudana. सूदन Aradhya. Join your hands, Aradhya. Keep your body steady. Don't move the body much, okay? Keep the body steady only. Not to move the body. Only the lips still. महानुभावान् Avan. भवान् Hmm. श्रेयो भोक्तुं भैक्षमपीह लोके Hmm. हत्वा हि Hatvartha. हत्वार्था कामान् तु Hmm. Guruni haiva. कुरूनि हैव Bhunji bhoga. पुञ्जीय भोगान् Rudhira pradigdha. रुद्य प्रदिग्धान् Third round over. Fourth round starts. Padmini ji. ॐ श्री परमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः Second slok by Arjun. Third by Ramya ji. Fourth by Aradhya. Fifth, fourth you have said. Aradhya has said the fourth one. Okay, fourth by Dhanya. Fifth by Aradhya. And then fifth round, Adya will start. Let me hear your first verse, Adya. Okay, start. Arjun said. उवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनारजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन Excellent. क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्दप. Very good. अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन यशोभ्यः प्रतियोत्स्यामि पूजार्हा वरिसूदन Very good. Adya. गुरुन् हत्वा हि महानुभावा श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् Fifth round. Aradhya. Please join your hands. Paramatmane Om Shri. ॐ श्रीमने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः. Very good. Second one, Padmini ji. Third one, Arjun. Fourth one, Ramya. Fifth one, Dhanya. And sixth round, Adya will start. Okay. श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. Very good. क्लैब्यं मास्मगमः पार्थ नैत्वत्त्वय्युपपद्यते Okay. Nai tattvai.
नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक् त्यक् त्यक्त्वोत्तिष्ठ. त्यक्तोत्तिष्ठ परन्दप। Very good. अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन. Very good. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरोनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। Good. Sixth round. Adya. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। That's Madhusudana. Okay. Now, second one, Padmini ji. Third one, Aradhya. Fourth, Arjun. Fifth, Ramya. And the seventh round, again now Dhanya will start. श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. दैव्यमात्मगमस्पार्था Nahi, नैतत्त्वयुपपद्यते Hmm. शूद्रं हृदयदार्ढ्यम् त्यक्त्वोत्तिष्ठ परन्तप। Very good. अर्जुन उवाच कथं भीष्मगमौ Katham Bhishmamaham Sankhye. भीष्ममौ सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। Very good. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् रुधिरप्रदिग्धान् Vitva. Rudhirapradigdha. Rapra has to happen. रुधिरप्रदिग्धान्. Okay. Correct. Seventh round. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः। Very good. So Aradhya will say the second one. Adya will say the third one. Padmini ji will say the fourth one. Arjun will say the fifth one. And the eighth round, Ramya ji will start. कश्मीदं विषमेदयाचुष्टमस्वर्तिकरमर्जुना। Okay, the connection was not so very good. Can you say again, Aradhya? Kutastva kashmalamidam vishame samupasthitam.
अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. श्रीराघवानुवाच कुतः कस्मामिदं विषमे समुपस्थितम् अनार्यजुष्टम् कीर्तिकरमर्जुन. आज्ञा. क्लैब्यमास्मगमः पार्थ नैतद्वयुपपद्यते क्षुद्रं हृदयदौर्बल्यं चक्रोत्तिष्ठ परन्तप. Very good. Padmini. अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन. Arjun. हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. Very good. Perfect. ॐ Rudhira Pratikhan. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। सञ्जय उवाच तन्तथा कृपयाविष्टं अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। Very good. Now, in this round, all are going to say the first verse only. So, I want to hear everybody's pronunciation. So, Arjun, say the first verse. ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। वाच मधुसूदनः. Good. Adya. ॐ श्री परमात्मने नमः. अथ द्वितीयोऽध्यायः सांख्ययोगः. सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं Vishidanta. Soft. विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः. Very good. Dhanya. ॐ श्री परमात्मने नमः. अथ द्वितीयोऽध्यायः. What happened? Athadvitiyodhyaya. Athastha Mahaprana. Dvitiyodhyaya. Dha Mahaprana. अथ द्वितीयोऽध्यायः सांख्ययोगः. Sankhya Kha Mahaprana. सांख्ययोगः. सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं Adya, you can mute yourself, Adya, so that Dhanya's voice I can hear. अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः. Very good. Aradhya. Loud, okay? ॐ श्री परमात्मने नमः.
Sanjaya Payavishtam Vishidantamidam Vakyam Vacha Madhusudanaha. Good. Everybody finished chanting the first verse? No, Padmini ji has not chanted. ॐ श्री परमात्मने नमः अथ द्वितीयोऽध्यायः साङ्ख्ययोगः सञ्जय उवाच तन्तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः Good, good. Now we are doing the second verse. Okay. Dhanya, start. श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् Vishame samupasthitam. विषमे समुपस्थितम् Sthitam. Sthi Mahaprana. अनास्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. Good. Adya. श्रीभगवानुवाच कुतस्त्वाकस्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. Good. Arjun. श्रीभगवानुवाच कुतस्त्वाकर्ष्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. Excellent. श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. Very good. Aradhya. ॐ श्रीभगवानुवाच कुतस्त्वकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. Very good. Padmini ji. क्लैब्यं Not yet. Not yet. Not yet. Huh. श्रीभगवानुवाच कुतस्त्वकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. Aradhya, wait. I'll finish with you, then you can go. Come here. Just say the third, fourth, and the fifth. Feeling sleepy. No, I'll finish with her now. Aradhya, say third, fourth, fifth, all at once, and then you go. Say Klaibyam Asma. क्लैब्यं मास्मगमस्तार्ता नैतत्त्वयुपपद्यते Shudram. शूद्रं हृदयदार्ढ्यं Yaktvottikha. तिष्ठपरन्तपा. Arjuna. अर्जुन उवाच Kam Bhishmamaham Sankhye. तं भीष्ममहं सङ्ख्ये Dronam cha. मधुसूदन. Ishubhe Pratyotsami. Join your hands, Aradhya. So then the slok will come very easily. Guruna Hatva. गुरून् हत्वा हि महानुभावा श्रेयो भोक्तुमिच्छन्ति
भोक्तुं भैक्षमपि लोके हत्वाहि तत्त्वार्थकामां गुरूनिहैव गुरूनिहैव भुञ्जीय भोगान् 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 रुधिरप्रदिग्धान् हृदिहरितान् Go, run, sleep off now. Oh, Sorry, Varsha ji, she is sleeping now. She yes, actually go school and sleep. started today. She wake up early. Okay, let her go. Or you have to go to put her to bed. You have to go. No, Okay. she will. So then, Aradhya, Hari Om. See you tomorrow. Hurry up. Hari Om. Go and sleep. I'm not leaving Mama. You will sleep on your own. Ha. Okay, Padmini ji, start. Third verse. क्लैब्यं मास्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रौ हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप. Arjun, you were trying to tell me something. Yes. I came back from school late as it's raining, and immediately I had to join. I haven't eaten my lunch yet, so can I say 3 to 5 and then go eat lunch? Okay. Yes. Okay. Thank you. क्लैब्यम् आस्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रौ हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप. अर्जुन उवाच कथं भीष्मगमः पार्थ No. Katham bhishmamaham sankhye. तं भीष्ममहौ सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन Varisudana alpaprana. गुरूनि हत्वा हि Not guruni. Guruna. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामौस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. Excellent. I love you very much, Arjun. You are awesome. You chant awesome. And though you are hungry, not had lunch, if it's 3 o'clock also, but still you came for this session to do your part. No, that's what makes me so proud of you. You're so precious, darling. Go eat a stomach full. Enjoy life. Go, go, go. Hari Om. Hari Om, darling. Okay. Ramya ji, third one. क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्दप. Good. Adya, third one. क्लैब्यम् आस्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप. Excellent. Dhanya, third one. क्लैब्यम् आस्मगमः पार्थ Partha, Partha, Mahaprana. क्लैब्यम् आस्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्दप. Excellent. Now start fourth one from you, Dhanya. अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये Sankhye, kha. सङ्ख्ये द्रोणं च मधुसूदन यशोभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन. Good. Adya, fourth one. अर्जुन उवाच कथं भीष्ममहं Katham, tha Mahaprana. कथं Not भीष्ममहं Bhishma, Bhishma. कथं भीष्ममहं सङ्ख्ये
द्रोणं च मधुसूदन इषुभिः प्रतियो Ishubhif, like that. Bhif. इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन. Very good. Arjuna Vacha. Myself, right? Sorry. Correct. Yes, go ahead. कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन. Very good. Padmini. अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन. Excellent. Now you start the fifth one, Padmini ji. गुरून् हत्वा हि We'll fix your tune today. महानुभावान्. We'll fix your tune today. Well, we'll fix it. Guruna hatva. गुरून् हत्वा गुरून् हत्वा Hi mahanubhavan. हि महानुभावान्. Bhavan. Okay, you go and attend her. We'll continue. You go and attend her and come. Dhanya, say the verse. No, you go and attend her and come. Dhanya, fifth one. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरोनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. Say Rudhira Pradigdhan. Rapra should happen. रुधिरप्रदिग्धान्. Correct. Adya. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. Very good. Excellent. Ramya ji. Guruna hatva hi mahanubhavan. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. रुधिरप्रदिग्धान्. Correct. Bashini, fifth verse. Hari Om darling. Have you eaten your lunch? Okay. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. Good. So Padmini ji for the tune. Guruna hatva. गुरून् हत्वा. So what you're doing? Guruna, like that is happening. No, you don't do like that. Guruna hatva. गुरून् हत्वा Hi mahanubhavan. हि महानुभावान्. Guruna hatva hi mahanubhavan. गुरून् हत्वा हि महानुभावान् Shreyo bhoktum श्रेयो भोक्तुं bhaikshyamapiha loke. भैक्ष्यमपीह लोके Shreyo bhoktum bhaikshyamapiha loke. श्रेयो भोक्तुं भैक्ष्यमपीह लोके Atvarthakamamstu gurunihaiva.
हत्वार्थकामांस्तु Don't go like that. गुरूणिहैव Don't go like that. Hatvartha, don't go like Hatvartha. हत्वार्थकामांस्तु You just allow me, no? Then you can repeat. Hatvartha kamamstu. हत्वार्थकामांस्तु Hatvartha. हत्वार्थकामांस्तु Wait. Hold on that Hatvartha in that same pitch. Hatvartha. हत्वार्थ Hatha. Hatvartha. हत्वार्थ Kamamstu. कामांस्तु Gurunihaiva. गुरूणिहैव Hatvartha-kamamstu gurunihaiva. हत्वार्थकामांस्तु गुरूणिहैव Punjiya. भुञ्जीय Bhogan. भोगान् Rudhira-pradigdhan. रुधिरप्रदिग्धान् Punjiya bhogan rudhira-pradigdhan. भुञ्जीय भोगान् रुधिरप्रदिग्धान् So, Shreyo bhoktum bhunjiya bhogan. Both are having same tune. So you mix these words now. Shreyo bhoktum bhunjiya bhogan. श्रेयो भोक्तुं भुञ्जीय भोगान् Shreyo bhoktum bhunjiya bhogan. श्रेयो भोक्तुं भुञ्जीय भोगान् Okay, now 1 and 3. Guru na hatvahi. गुरून् हत्वा हि Again you started that. Guru na like that you have started. Guru na hatvahi. गुरून् हत्वा हि Don't go गुरून् like that. No. Guru na hatva. Guru same. Guru na hatva hi. गुरून् हत्वा हि Hatvartha kamamstu. हत्वार्थकामांस्तु Okay, so these two will go same. This you will slowly get over there. Kids will get bored, so we'll attend the kids again. Okay, so now Dhanya, what I'm going to do for you, I'm just going to say half word somewhere in between, and you have to say from that word. Okay, anything will come. Be attentive. Anarya. अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन Continue. Till I say you have to continue. क्लैब्यं मास्मगमः पार्थ नैव Partha. Pronunciation. पार्थ नैतत्त्वय्युपपद्यते शूद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्दप Ashrupurna. अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं Pujarha. पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि हलोके हत्वार्थकामांस्तु गुरूनिहैव Vishame samupasthitam.
विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन द्रोणं च द्रोणं च मधुसूदन यशोभः प्रतियोत्स्यामि पूजार्हा वरिसूदन भैक्ष्यमपीह भैक्ष्यमपीह लोके हत्वार्थकामां हत्वार्थथ महाप्राण हत्वार्थकामांस्तु गुरोनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् रुधिध महाप्राण रुधिरप्रदिग्धान् रुधिरप्रदिग्धान् प्रधीन प्रदी only रुधिरप्रदिग्धान् रुधिरप्रदिग्धान् हृदय दौर्बल्यम् हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परन्दप excellent oh my sweet tooth after that अर्जुन उवाच कथं भीष्ममहं भीष्म भीष्ममहं सङ्ख्ये द्रोणं च विषीदन्तमिदौ वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलं कीर्ति अकीर्तिकरमर्जुन क्लैव्यं excellent you are well prepared okay now you can go tomorrow for you we will do 6 to 10 others I'm going to see and then decide but for you it will be like this 6 to 10 okay Hari Om Sweetu, very happy. You made my day. Now you have raised the bars. Others are scared now. They have to prepare. Now they know what they have to do. If you want to watch them, you can wait. But if you want to go, you can go. You are done with your practice for today. Hari Om. Hari Om, darling. Hari Om, Sweetu. Okay, so now let us take in Adya. Adya, you have memorized all 5, right? Adya? You can unmute? Yes? Okay. So let us start with you. Kutastva. कुतस्त्वाकस्मलमिदम् कुतस्त्वाकस्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन Ashrupurna. अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः No, Madhusudana is correct. Don't change. मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन Very good. Continue. Till I say you should continue. The flow should be maintained. Magamah partha naitattvayupapadyate Ishubhi. Ishubhih pratiyoshyami pujarha varisudana Tyaktvottishta. Tyaktvottishta parantapa. Continue. With the flow. Flow maintain. Tyaktvottishta parantapa. Ishubhih Arjuna Uvacha. Arjuna uvacha katham Mahaprana. katham bhishmamaham Mahaprana. katham bhishmamaham sankhe Sankhe. Also should come nice Mahaprana. sankhe dhronam cha No, dhro is alpa prana, not to say dhro. Dhro. Dhronam cha.
द्रोणं च मधुसूदन Continue. पुष्पैः प्रतियोत्स्यामि पूजार्हा वरिसूदन Continue. गुरुन् हत्वा हि Bhaikshamapiha. भैक्षमपीह लोके हस्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् Vishame विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यं Naitatvai नैतद्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप Excellent, my dear. Excellent. So now, 2 points you have to remember. Flow you have to maintain, and Mahaprana. Especially where Katham Bhishma Maham Sankhya, that Kathastha, Bhishmastha, and Sankhya. These have to come. Rest everything you have done very well. You have memorized 6 to 10. Okay. So try how many you can, and otherwise tomorrow we will revise for you that. Okay. Hari Om, darling. If you want to wait, you can. Otherwise, you can read. Hari Om. See you tomorrow. Hari Om. Hari Om. Vashini, have you memorized 1 to 5? Yes. Okay. Let us start with you. Vishame. समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जन क्लैब्यं नास्मगमः पाठ नैतत्त्वेयुपपद्यते That year, let it come nicely. Nai. Tvayupa. Double E is there. Tvai. It has to happen. Naitattvayupapadyate. नैतत्त्वेयुपपद्यते दुःखं हृदय दौर्बल्यम् त्यक्तोत्तिष्ठ परन्तप निषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच तमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जन पूजार्हा वरिसूदन Guruna. महत्त्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके तत्त्वार्थकामांस्तु गुरूनिहैव भोगान् रुधिरप्रदिग्धान् Hridaya Daurbalyam. त्यक्तोत्तिष्ठ परन्तप Not Hishtati. Tyaktvottishthati. त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहौ सङ्ख्ये द्रोणं च Ashrupurna. अश्रुपूर्णाकुलं निषीदन्तमिदं वाक्यम् उवाच मधुसूदनः Guruni Haiva. शैव Guruni Haiva. कामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् Akirti. करमर्जन क्लैब्यं नास्मगमः पाठ नैतत्त्वेयुपपद्यते
शुद्धं हृदय क्षुद्र no क्षुद्र. शुद्धं हृदय दौर्बल्यं Good. त्यक्तोत्तिष्ठ परन्तप. Excellent, Bashini. You have memorized it very well. Have you memorized 6 to 10? Yes. Okay, so tomorrow for you, we will do 6 to 10. Okay. If you want, you can wait. Otherwise, you can leave. Does your sister need any medicine for cough? She's coughing a lot. Yes. Hmm. She's Okay. taking medicine. She's taking medicines. Hari Om, darling. Hari Om Vaishali. Hari Om. Okay, so Ramya ji, Padmini ji, have you both memorized 1 to 5? Both of you memorized? Yes. Okay. Okay, fine. So we will do one by one. So Ramya ji, we'll start first with you. Kashmalamidam. कुतस्त्वा कश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यम् आस्मगमः पाथ Sharhavari Sudana. हरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु Dantam. विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कश्मलमिदं विषमे Hatvartha. हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् Akirti. अकीर्तिकरमर्जुन कैब्यम् आस्मगमः पाथ नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं Pratiyotsyami. इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् Tattvai. नैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ Teyo Bhoktum. प्रियो भोक्तुं भैक्ष्यमपीह लोके हत्वाथ कामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. Very good. Nicely done. You have memorized 6 to 10? Because of Arjun, I sat with him. Good, he's doing very well. I'm so happy. Register it. Just hi Arjun. Yes. I'm so happy for you. Okay. Padmini ji, let us start. Ishubhi. इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वाथ कामांस्तु गुरूनिहैव भुञ्जीय भोगान्. Idam vakyam. Vakyam. इदं वाक्यं Uvacha. उवाच Correct. उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् Ashrupurna. अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच Anarya. अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैब्यम् आस्मगमः पार्थ नैतत्त्वय्युपपद्यते भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव
भुञ्जीय भोगान् रुधिरप्रदिग्धान् Vedantam. विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वकश्मलमिदं विषमे समुपस्थितम् Pratiyotsyami. अनार्यजुष्टम् प्रतियोत्स्यामि पूजार्हा वरिसूदन Good. गुरून् हत्वा Yes. हि Good. महानुभावान् Well done, श्रेयो Padmini ji. भोक्तुम् Well done. Good. Both of you have done very well. So tomorrow from 6 to 10 we will see. We'll do the closing prayers. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu. Hari Om. See you all tomorrow for 6 to 10. Hari Om. Has the date announced for the competition 26th and 27th of April? April. Yeah, I think for the adults, it is for category 4, it is 27th. For the kids, it is on 26th. Okay, fine. Okay. Hari Om Arjun. Is How it many not score? 19th? Sorry? 19th, is it? Is it not 19th and 20th? Prelims. Oh my God, I'm sorry. I've seen the wrong date. Finals is on 27. Finals is next 26. week, is it? No, finals is 26, 27. 19 is prelims. Okay, 20. Is it first round is on 19 and 20. Prelims is on 20th. Okay, okay. So the competition is on 19th and 20th. Okay. Those selected only is Yeah. 26, 27. Okay. So then I'll just calculate how many Yes, days yes. and then we should do it then. Okay. I have to really look up. I mean, it's very only first try. I'm very confident. I mean, I will try to get the pronunciation. But when we are saying it so many times in the class, it happens. Normally, it happens. If we are chanting so many times, it comes. So we are now only on 24th today. So we have got 1 week of this we have, and plus 2 weeks plus almost 3 weeks of the next week we have. So we'll do it. Okay. Okay. Hari Om. Hari Om. Hari Om Arjun. Hari Om. Hari Om. Hari Om, darling. Thank you.